श्री हनुमान स्तोत्रम सर्वारिष्ट निवारकं शुभकरं पिंगाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं लंकाद्वीपभयंकरं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिंगलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मण प्राणदाता आनेताभेषजाद्रेर्लवण जलनिधे लंघने दीक्षितो यः वीर श्रीमान हनुमान मम मनसि वसन कार्य सिद्धुं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमान स्तोत्रम सर्वारिष्ट निवारकं शुभकरं पिंगाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं लंकाद्वीपभयंकरं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिंगलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मण प्राणदाता आनेताभेषजाद्रेर्लवण जलनिधे लंघने दीक्षितो यः वीर श्रीमान हनुमान मम मनसि वसन कार्य सिद्धुं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमान स्तोत्रम सर्वारिष्ट निवारकं शुभकरं पिंगाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं
लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मणप्राणदाता आनेताभेषजाद्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरः श्रीमान् हनुमान् मम मनसि वसन् कार्यसेद्धुं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमान स्तोत्रम् सर्वारिष्ट निवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मणप्राणदाता आनेताभेषजाद्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरः श्रीमान् हनुमान् मम मनसि वसन् कार्यसेद्धुं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमान स्तोत्रम् सर्वारिष्ट निवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः
पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मण प्राणदाता आनेताभेषजाद्रेर्लवण जलनिधे लङ्घने दीक्षितो यः वीर श्रीमान् हनुमान् मम मनसि वसन कार्य सेद्धुं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमान स्तोत्रम् सर्वारिष्ट निवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मण प्राणदाता आनेताभेषजाद्रेर्लवण जलनिधे लङ्घने दीक्षितो यः वीर श्रीमान् हनुमान् मम मनसि वसन कार्य सेद्धुं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमान स्तोत्रम् सर्वारिष्ट निवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मण प्राणदाता आनेताभेषजाद्रेर्लवण जलनिधे
लङ्घने दीक्षितो यः वीर श्रीमान् हनुमान् मम मनसि वसन् कार्यसेद्धुं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमान स्तोत्रम सर्वारिष्ट निवारकं शुभकरं पिंगाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मण प्राणदाता। आनेताभेषजाद्रेर्लवण जलनिधेः लङ्घने दीक्षितो यः वीर श्रीमान् हनुमान् मम मनसि वसन् कार्यसेद्धुं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमान स्तोत्रम सर्वारिष्ट निवारकं शुभकरं पिंगाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मण प्राणदाता। आनेताभेषजाद्रेर्लवण जलनिधेः लङ्घने दीक्षितो यः वीर श्रीमान् हनुमान् मम मनसि वसन् कार्यसेद्धुं तनोतु। मनोजवं मारुततुल्यवेगं
जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमान स्तोत्रम् सर्वारिष्ट निवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुख विजयी लक्ष्मण प्राणदाता आनेताभेषजाद्रेर्लवण जलनिधेः लङ्घने दीक्षितो यः वीर श्रीमान् हनुमान् मम मनसि वसन् कार्यसेद्धुं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्।